यस्यां कामस्वं पुरुषाणकम् अश्वपूर्वामस्तिनादप्रभवति पद्मे स्थितां पद्मवर्णां तामिमोदप्रयेष्यम् चन्द्राभासां श्रियं लोके देवजुष्टामुदाराम् आं पद्मिनीं शरणमहं प्रपद्ये रश्मिर्मे नश्यतां त्वां वरुणे आदित्यवर्णे तपसोति जातो वनस्पतिस्तपसो च बिल्वसे। महादेवी गायत्री अंबिका सर्वदेवी नमः। मंडलाभिषेके यागपूजाक्रमे अलंकार दीपाराधन महोत्सव समय अष्टोत्तर पूजार्थम अद्य करिष्ये। ओम गायत्री नमः। ओम सावित्र्यै नमः। ओम सरस्वतये नमः। ओम नित्यपुष्टायै नमः। ओम अभयस्तधारिण्यै नमः। ओम पंचमकुटभूषिण्यै नमः। ओम चंद्रचूडाधारिण्यै नमः। ओम कान्ताय नमः। ओम कमलायै नमः। ओम मोघसम्भव्यै नमः। ओम शङ्कुचक्रधारिण्यै नमः। ओम त्रिशूलिन्यै नमः। ओम नन्दगोपालकुलवर्धिन्यै नमः। ओम ब्राह्मणयज्ञोपवीत महामन्त्रपूजितायै नमः। ओम ब्राह्मणकुलदेविन्यै नमः। ओम ब्राह्मणकुल अंशधारिण्यै नमः। ओम गायत्री मन्त्रभूषितायै नमः। ओम अखिलाण्डधारिण्यै नमः। ओम भूमण्डलधारिण्यै नमः। ओम भुवर्मण्डलधारिण्यै नमः। ओम सुवर्मण्डलधारिण्यै नमः। ओम राक्षसमण्डलधारिण्यै नमः। ओम तपोमण्डलधारिण्यै नमः। ओम अदल विदल सुदल भादाल रक्षादल महादल सिंहादल स्वरूपिण्यै नमः। ओम अखिलाण्डकोटि ब्रह्माण्ड नायकी अगार उगार मகார ஓங்கார பிரணவாகார தாரிணி பஞ்சமுக காயத்ரி அம்பிகா விக்கிரகாயை நமோ நமः. நானாவித பரிமள பத்ர புஷ்பாஞ்சலி. पुष्पवान् प्रजावान् पशुमान् भवति। एवं वेद यो वामायतनं वेद आयतनवान् भवति। अपामायतनो आयतनवान् भवति। वायुर्वा अपामायतनो आयतनवान् भवति। असो वैतपन्नपामायतनो आयतनवान् भवति। चन्द्रमा वा अपामायतनो आयतनवान् भवति। नक्षत्राणि वा अपामायतनो आयतनवान् भवति। पर्जन्यो वा अपामायतनो आयतनवान् भवति। संवत्सरो वा अपामायतनो आयतनवान् भवति। संवत्सरस्यायतनं वेद आयतनवान् भवति। आपो वै संवत्सरस्यायतनो आयतनवान् भवति। य एवं वेद यो वामायतनं वेद क्षणामं प्रतिष्ठितां वेद प्रत्येव तिष्ठति न कर्मणा न प्रजया धनेन त्यागे एके अमृतत्वमानशुः परेण नाकं निहितं गुहायां विभ्राजते दत्यतयो विशन्ति। वेदान्त विज्ञान सुनिश्चितार्थाः सन्न्यासयोगाद्यतयः शुद्ध सत्त्वाः ते ब्रह्मलोके परान्तकाले परामृतात् परिमुच्यन्ति सर्वे। दह्नं विपापं परमेष्वभूति यत्पुण्डरीकं पुरमध्य सर्गस्थं तत्रापि दग्नं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम्। यो वेदादौ स्वरप्रोज्ञायै नमः। चतुर्वेदपारायण गृह्यसूत्रपारायण शिवसूत्रपारायण शैवागमपारायण ध्यानपारायण स्तोत्रपारायणं च समर्पयामि। गायत्री अंबिका देवी நவகநாயகியே காயத்ரி நலங்கள் யாவும் தருபவளே காயத்ரி மங்கள வடிவான சங்கரியே மங்கள வடிவான சங்கரியே மாதவன் சோதரியே வைஷ்ணவியே மங்கள வடிவான சங்கரியே மாதவன் சோதரியே வைஷ்ணவியே நவகிரக நாயகியே காயத்ரி நலங்கள் யாவும் தருபவளே காயத்ரி. குங்குமத்தில் சிரிக்கின்ற கற்பகாம்பிகே மயிலை கற்பகாம்பிகே. குங்குமத்தில் சிரிக்கின்ற கற்பகாம்பிகே மயிலை கற்பகாம்பிகே குலமாத சௌபாக்கிய காமாட்சியே காஞ்சி காமாட்சியே. குங்குமத்தில் சிரிக்கின்ற கற்பகாம்பிகே மயிலை கற்பகாம்பிகே குலமாத சௌபாக்கிய காமாட்சியே காஞ்சி காமாட்சியே. கங்கை கரை அரசாளும் விசாலாட்சியே காசி விசாலாட்சியே கலைகள் எல்லாம் தந்தருளும் மூகாம்பிகே கொல்லூர் மூகாம்பிகே. நவகிரக நாயகியே காயத்ரி காயத்ரி நலங்கள் யாவும் தருபவளே காயத்ரி காயத்ரி காயத்ரி. ஓம் சாந்தி சாந்தி சாந்தி. மகாதேவி பிராமண பூஜிதா தாரிணி யஜ்ஞோபவீத மகாமந்திரதாரிணி சர்வே காயத்ரி அம்பிகா தேவியை நமோ நமः. மண்டலாபிஷேக நித்யோபசார சத்யோபசார ராஜோபசார சத்திர சாமர விகீத ஞாத வேதாந்த மந்திர சகல புஷ்பாந்தன பிரார்த்தன நமஸ்காராணாம் சமர்ப்பயாமி.